ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य वयं समासाश्रयविधिप्रकरणे भवामः। अस्मिन् प्रकरणे अस्माभिः तावत् गतपाठे क्रमशः इमे विषयाः पठिताः। तत्र मुम् विधानम् अस्माभिः पठितं, नाम समासम् आश्रित्य यः मुमागमः भवति तस्मिन् विषये अस्माभिः कानिचन वार्तिकानि पठितानि। तत्र आदौ तु भ्राष्ट्राग्न्योरिन्धे इति वार्तिकं पठितं। तस्य भ्राष्ट्रमिन्धः अग्निमिन्धः इति उदाहरणद्वयं साधितं। ततः वार्तिकं पठितं गिले गिलस्य, तस्य तिमिङ्गिलः इति उदाहरणं साधितं। तस्य प्रत्युदाहरणं गिलगिलः इत्यपि दृष्टं। ततः परम् अस्माभिः वार्तिकं पठितं गिलिगिले च इति। तस्य तिमिङ्गिलगिलः इति उदाहरणं साधितं। ततः परं पुनः अग्रिमं वार्तिकं पठितम् उष्णभद्रयोः करणे इति। उष्णं करणं भद्रं करणम् इति उदाहरणद्वयं तस्य पठितं। ततश्च रात्रेः कृतिविभाषा इति सूत्रम् अस्माभिः आरब्धम्। रात्रेः कृतिविभाषा इत्यत्र विशिष्टः कश्चन विचारः अपि कृतः, नाम उत्तरपदाधिकारे तदन्तविधिर्नास्ति इति अत्र न सम्बद्धं भवति। कुतः? यतः रात्रिशब्दात् कृतप्रत्ययः एव न सम्भवति। अतः कृतप्रत्ययस्य रात्रिशब्दात् असम्भवात् तत्र कृदन्तम् एव ग्राह्यं भवति। अतः अत्र विधानसामर्थ्यादेव कृदन्तस्य ग्रहणं भवति, न तु केवलस्य कृतप्रत्ययस्य। अपि च अस्य अस्माभिः तत्र उदाहरणद्वयं साधितं विकल्पेन। रात्रिञ्चरः, रात्रिचरः, रात्रिमठः, रात्र्यटः एवम् एतावत्पर्यन्तं रात्रेः कृतिविभाषा इत्यस्य कश्चन विचारः अस्माभिः कृतः, कश्चन अवशिष्टः विचारः अधुना अस्ति कर्तव्यः। अग्रे यः विचारः इदानीं करिष्यते तस्मिन् प्रत्युदाहरणानि कानिचन भवन्ति, अथवा केचन सैद्धान्तिकाः विचाराः भवन्ति। इत्येवञ्च अस्माकं 13 पाठः गतपाठः प्रवृत्तः। इदानीं 14 पाठः अस्माकम् अस्य प्रकरणस्य आरब्धः भवति। समीचीनं। तर्हि व्याख्यायाम् अस्माभिः कः विचारः क्व त्यक्तः, कुतश्च अग्रे अस्माभिः पठनीयम् अस्ति चेत् अन्तिमा पङ्क्तिः तदेव। रात्रिमठः, रात्र्यटः इति। रात्रिमठः रात्र्यटः इति सुप्युपदे मूलविभुजादित्वात् कः उपपदसमासः सुब्लुक् पक्षे मुम् इति पठितम् आसीत्। इतः अग्रे पश्यन्तु, पङ्क्तिः अस्ति ननु। ननु रात्रिमन्यः इत्यत्रापि मुम् विकल्पः स्यात् इत्यत आह। एवं किल? तत्र आत्मानं रात्रिं मन्यते इत्यस्मिन् विग्रहे प्रयोगः सिद्ध्यति। तत्र रात्रिं मन्यः इति। तर्हि तत्रापि विकल्पेन मुम् स्यात्, परन्तु तत्र विकल्पेन मुम् नापेक्षितः। रात्रिमन्यः इति प्रयोगः न भवति, अनिष्टः प्रयोगः। कः प्रयोगः? रात्रिमन्यः। प्रयोगः कः अपेक्षितः? रात्रिं मन्यः। नाम रात्रिशब्दात् तत्र नित्यः एव नुम् अपेक्षितः। नुमः क्षन्तव्यः, नुम् न मुम् इति। नित्यः एव मुम् अपेक्षितः। मुमः विकल्पः तत्र नेष्टः,
परन्तु एतेन सूत्रेण प्राप्यमाणं वर्तते खलु किमुक्तं कृदन्ते परे रात्रिशब्दस्य मुं भवति इति उच्यमानं वर्तते खलु न वा। अतः तत्रापि मुं विकल्पः स्यात्। अत आह किम् आह अखिदर्थम् इदं सूत्रम् इति। नाम इदं सूत्रं यद्वर्तते तद् अखिदर्थं वर्तते। नाम तत्र ख इति यस्य सः खित्, न खित्, अखित्। अखित् अर्थः यस्य तत् अखिदर्थम्, अथवा अथवा अखिदे इदम् अखिदर्थम् इति, अथवा अखित् प्रयोजनम् अखिदर्थम्। तद् अखिदर्थम् इदं सूत्रं नाम अखिदः कृते इदं सूत्रं वर्तते इति तत्र पङ्क्तेः आशयः अवगन्तव्यः। कथयति व्याख्याता खितित्विति। मूले किमुक्तं खितितु अरुर्द्विषजदन्तस्य इति नित्यमेव वक्ष्यते। कथयति अग्रे खितितु इमं मुं विकल्पं बाधित्वा पूर्वविप्रतिषेधेन अरुर्द्विषदजन्तस्य मुम् इति नित्यमेव मुमः विधानं कृदधिकारे वक्ष्यते इत्यर्थः इति। नाम कृदधिकारे अत्र अरुर्द्विषदन्तस्य मुम् इत्यनेन सूत्रेण खिति परतः, नाम खिदन्तम् उत्तरपदं यदा परतः भवति तस्मिन् खिदन्ते उत्तरपदे परतः नित्यतया एव मुं भवति। कस्य? पूर्वपदस्य। एवं किल। एवं तर्हि अत्र रात्रिमन्यः इत्यत्र रात्रि इति पूर्वपदं, मन्य इति उत्तरपदं। मन्य इति अस्ति खलु तत् खिदन्तं वर्तते। तस्य अन्ते कश्चन खित् इति कश्चन प्रत्ययः तादृशः कृतः वर्तते यः खित् वर्तते। खिदन्ते उत्तरपदे परतस्तु नित्यतया मुं विवक्षितः, मुम् अपेक्षितः। अतः पूर्वविप्रतिषेधेन तत्र कृदन्तप्रकरणे वक्ष्यति इत्यर्थः। तर्हि कथं खिदन्तत्वं वर्तते? नाम खिदन्तोत्तरपदत्वं कथं वर्तते? रात्रिमन्यः इत्यस्य तस्य रूपसिद्धिं दर्शयति कः? व्याख्याता। पश्यन्तु, रात्रिमन्य इति इतः पश्यन्तु, आत्ममाने खश्च इति खश् मन्धातोः खशि सति तत्र मन्य इति मन् खश् तद् सर्वम् अग्रे कथयन् अस्ति। पश्यन्तु, आत्ममाने खश्च का स्थितिः? मन् खश्। खशः शित्वेन, खशः शित्वं वर्तते। खकारस्यापि संज्ञा भवति, तत्र अ इत्येव अवशिष्यते तस्य। तर्हि मन् अ इति यः अस्ति खश् सः शित्। अतः कथयति खशः शित्वेन सार्वधातुकत्वात् तस्मिन् परे दिवादिभ्यश्चन् इति शनि। एवं किल। खित्वा नित्यं मुमिति भावः। दिवादिभ्यः शन् इति नाम शित्वा तत्र खशः शित्वात् शन् विकरणप्रत्ययः तत्र मध्ये आगच्छति इति। अतः मन् य दैवादिकः एषः धातुः। कः? मन् धातुः। अतः मन् य एवं खलु, तदेव उक्तं खलु। खशः शित्वेन सार्वधातुकत्वात् तस्मिन् परे दिवादिभ्यः शन्, नाम तस्मिन् खशि परतः शन् इत्यर्थः। अतः मन् य अ इति शनि खित्वा नित्यमेव। तर्हि अस्तु, मन् य अ इत्यवस्थायां य अर्थात् श्यनः य सः य अ इत्यत्र पररूपं कर्तव्यं। मन् य इत्येव लभ्यते। ततश्च खित्वा नित्यं मुमिति भावः। तर्हि मन्य इति यत् साधितम् अस्माभिः तस्य खिदन्तत्वम् अस्ति खलु। तस्य यतः कुतः तस्य अन्ते यः प्रत्ययः तस्य खित्वं वर्तते। अतः खित्वात् नित्यमेव मुं भवति। केन? अरुर्द्विषदन्तस्य मुम् इत्यनेन। तच्च सूत्रं सविस्तरम् अस्माभिः कृदन्तप्रकरणे पठिष्यते इति तु उक्तं। परन्तु अत्र कुतः अयं विचारः उपस्थापितः नाम रात्रेः कृतिविभाषा इत्यनेन
विकल्पेन मुं स्यात्, परन्तु सत्यं रात्रिञ्चरः, रात्रिचरः, रात्रिमठः, रात्र्यटः इत्यादिषु प्रयोगेषु विकल्पेन एव मुम् अपेक्षितः। परन्तु तत्र ये प्रयोग रात्रिमन्यः इत्यत्र खिदन्ते परतः नित्यतया मुं नापेक्षितः, क्षन्तव्य विकल्पेन मुं नापेक्षितः, नित्यतया एव मुम् अपेक्षितः इति। तर्हि तत्र भवन्तः विकल्पं न शङ्कन्तां, परन्तु तत्र तु तदेव अरुर्द्विषदजन्तस्य मुम् इत्यनेन सूत्रेण नित्यतया एव मुं भविष्यति। अतः रात्रिं मन्यः इत्येव प्रयोगः तत्र व्यवहर्तव्यः। रात्रिमन्यः इति मुं रहितः प्रयोगः अशुद्धः असाधुः प्रयोगः इति सिद्धान्तः। समीचीनं। शङ्का कुतः जातः नाम रात्रिं मन्यः इत्यत्रापि रात्रिशब्दः अस्ति, परतः कृदन्तम् उत्तरपदञ्च वर्तते। किं मन्य इति तत्र खश् इति प्रत्ययः यः विहितः सः कृतप्रत्ययः एव, परन्तु तत्र नियमः कश्चन क्रियते। खिदन्ते उत्तरपदे परतः कः तत्र प्रत्ययः खश् इति, स च खित्। खिदन्ते उत्तरपरतः मुं विकल्पो नापेक्षितः, परन्तु नित्यतयैव मुम् अपेक्षितः इत्यर्थः। समीचीनम्। एवञ्च एतावान् विषयः भवति तत्र रात्रेः कृतिविभाषा इति सूत्रे। इदानीं तत्र अग्रिमं सूत्रम् अस्ति द्रष्टव्यं। तत्र अग्रिमं सूत्रं भवति सहस्य सस्संज्ञायाम् इति। तद् रात्रेः कृतिविभाषा अष्टाध्याय्यां क्व वर्तते इति चेत् 170तमं सूत्रं वर्तते, षष्ठाध्यायस्य 3. पादे। अग्रिमं सूत्रं सहस्य सस्संज्ञायाम् इति चेत् 870तमं सूत्रं वर्तते। रात्रेः कृतिविभाषा 270तमम् अस्तु। तर्हि तन्मध्ये कानिचन सूत्राणि पूर्वं पठितानि, कानिचन पठिष्यन्ते। कानि सूत्राणि वर्तन्ते पश्यन्तु। नलोपो नयः पठितं, तस्मान्नुडचि इत्यपि पठितं, नभ्राण्णपान्नवेदाना सत्यानमुजिनकुल नखनपुंसकनक्षत्रनक्रनाकेषु प्रभृत्या इत्यपि पठितम्। एकादिश्चैकस्य जादुकू इति 1विंशतिः इत्यपि पठितम्। 1विंशतिः इत्यादीनि रूपाणि साधितानि। अग्रे नवो प्राणिष्वन्यतरस्याम् इति पठितं वा न स्मरामि। अस्तु, तदनन्तरं सहस्य सस्संज्ञायाम् इति सूत्रं वर्तते। समीचीनं। नगोप्राणिष्वन्यतरस्याम् इति पठितं प्रायः, सत्यं। नभ्राण्णपान् इत्यस्मादनन्तरमेव पठितमासीत् इति स्मरामि। नगाः वृक्षाः, अगाः वृक्षाः इत्यादयः प्रयोगाः तत्र दृष्टाः। भवतु नाम। ततः परम् इदानीम् अष्टाध्याय्यां सहस्य सस्संज्ञायाम् इति सूत्रं पठति। यद्यपि अस्य सहस्य सस्संज्ञायाम् इति सः स्थाने स इति भवति इत्येतत् सम्बद्धं सूत्रम् अव्ययीभावे चाकाले पूर्वं पठितम् अस्ति। ओपसर्जनस्य इत्यपि पूर्वं पठितं वर्तते, परन्तु तत्र सहस्य सस्संज्ञायाम् इत्यस्मात् सहस्य सः इति अनुवर्तते इति यस्मात् सूत्रात् अनुवर्तनं भवति स्म, क्व अव्ययीभावे चाकाले, तत् सूत्रम् इदानीम् अस्माभिः पठ्यमानं वर्तते। अस्तु, पदपरिचयं कुर्मः। सहस्य, सः इति शब्दस्य षष्ठीविभक्तेः एकवचनं। सः इति अव्ययं तस्य प्रकृतेः अनुकरणं विधाय षष्ठी प्रयुक्ता निर्देशार्थं, यद्यपि तद् अव्ययं। लोके तु सः इत्येव। सः द्वितीयं पदं किं? सः। अत्र स इति अकारान्तस्य शब्दस्य प्रथमाविभक्तेः एकवचनम् अस्ति, न तु तच्छब्दस्य प्रथमाविभक्तेः एकवचनम् अस्ति। तच्छब्दः अत्र न शङ्कनीयः।
अत्र स इति अकारान्तः शब्दः वर्तते। संज्ञायाम् इति पुनः अग्रे सप्तम्यन्तं पदं भवति, सप्तमीविभक्तेः एकवचनं भवति तत्। समीचीनं। ततः अत्र उत्तरपदे इति अधिकारस्य अनुवर्तनं तु अस्ति एव, वयं जानीमः। भवतु। एवं तर्हि अस्माभिः सूत्रार्थः द्रष्टव्यः। शेषपूर्णेनैव सूत्रार्थः व्याख्यातः केन? मूलकारेण, ग्रन्थकारेण। किं कथयति? उत्तरपदे, नाम सहस्य सः इति आदेशः भवति कदा? उत्तरपदे परतः। किमपि व्याख्याता कथयति वा? आं, कथयति। उत्तरपद इति शेषपूर्णेन उक्तमिदं, शेषपूर्णेन सूत्रं सूत्रार्थः उक्तः, सूत्रार्थः कृतः इत्यर्थः। अस्तु। अग्रे कथयति सः इत्यस्य स इत्यादेशः स्यात् उत्तरपदे इत्यर्थः। अयं च सूत्रार्थः अपि अस्माभिः ज्ञातः। अग्रे कथयति वोपसर्जनस्य इत्यपवादः इति। वोपसर्जनस्य इति अस्ति खलु, तदपि सूत्रम् अस्माभिः पठितमासीत्। सः पुत्रः, सच्छात्रः, सः छात्रः विकल्पेन भवति इति स इति आदेशः, तस्य अयम् अपवादः। विकल्पः विकल्पेन न, वोपसर्जनस्य इत्यनेन वा इति उच्यते, विकल्पेन इति, परन्तु एतेन तु नित्यत एव करिष्यते। अस्तु। मूले किं कथयति? उदाहरति। किम् उदाहरति? सपलाशम् इत्युदाहरति। सपलाशम् इत्यस्य कृते कथयति व्याख्याता किं? तेन सहेति तुल्ययोगे इति बहुव्रीहिः वनविशेषस्य संज्ञा गम्यमाना स्यात्, तदा एव एषा व्यवस्था। समीचीनं। तर्हि सः पलाशेन अथवा पलाशेन सः इति तत्र लौकिकविग्रहः कर्तव्यः। अलौकिकविग्रहस्तु तत्र तदेव पलाश टा सः इति। तेन सहेति तुल्ययोगे व्याख्याता कथयन् अस्ति खलु, तत्सूत्रम् अस्माभिः विस्तरेण पठितं च बहुव्रीहौ। तेन सहेति तुल्ययोगे इत्यनेन बहुव्रीहि समासः, प्रातिपदिकसंज्ञा सुलुक् सः पलाश इति। तत्र सहस्य ससंज्ञायाम् इत्यनेन सूत्रेण सः इत्यस्य स्थाने स इति आदेशः, अतः स पलाश सु अं कुतः? नपुंसकलिङ्गत्वात्। सपलाश पूर्वरूपं सपलाशम् इति सिद्ध्यति। कुतः कथयति? सपलाशमिति नपुंसकलिङ्गे कुतः इति चेत् व्याख्याता कथयति वनविशेषस्य संज्ञेयं सपलाशं वनं, नाम इदं वनं सपलाशं वर्तते इत्यर्थः। समीचीनम्। आं, भवतु। अग्रे किं कथयति? नाम संज्ञायामेव किमपि वनम् अस्ति प्रसिद्धं, तस्य नाम स्यात्, तस्य संज्ञा एषा किं? सपलाशं। भूभागस्य कस्य वनस्य इदं नाम, तत्तु तदर्थं तु ऐतिह्यं द्रष्टव्यं, नाम इतिहासो मृग्यः, इतिहासः अन्वेष्टव्यः इत्यर्थः। भवतु। अग्रे किं कथयति? संज्ञायां किं सः युद्ध्वा, नाम संज्ञायां गम्यमानायाम् एव अयम् आदेशः सः स्थाने स इति आदेशो भवति। संज्ञा यदि गम्यमाना नास्ति तर्हि तु अयम् आदेशो न भवति, सः इति तथैव तिष्ठति इति कथयति। सः युद्ध्वा सहे च इति क्वनिभू इति कथयति। नाम अत्र सः युद्ध्वा इति प्रयोगे सः इति उपपदे सः योधितवान् इत्यस्मिन् अर्थे सः इति उपपदे सति युध् धातोः सहे च इति सूत्रमग्रे पठिष्यते अस्माभिः, तेन क्वनिप् इति प्रत्ययः भवति।
अतः क्वनिपः क्वनिपः किम् अवशिष्यते? वन् इति अवशिष्यते। अतः सः युध् वन् मेलयामः यदि सः युध्वन् इति शब्दः सिद्धः भवति। अतः तस्य प्रथमाविभक्तेः एकवचने सः युध्वन् शब्दात् सुप्रत्ययः उपधादीर्घः न सोर्लोपः न लोपे च सति यथा राजा इति साध्यते तद्वत् सः युध्वा इति प्रयोगः सिद्धः भवति। समीचीनम् इति अत्र अभिप्रायः। ततश्च अग्रे कथयति असंज्ञात्वान्न स्वभावः। तदेव संज्ञा नास्ति एषा, अतः स्वभावोऽपि अत्र न भवति, सः युध्वा इत्येव उच्यते इति एतावान् विशेषः एतत् सूत्रगतः। समीचीनम्। इदानीं सः इत्यस्य स इति आदेशविधायकम् इतोपि एकं सूत्रम् अस्माभिः पठ्यते। तच्च सूत्रम् एवं भवति। अग्रिममेव सूत्रम्, अष्टाध्याय्यामपि साक्षात् अग्रिममेव सूत्रं वर्तते, ग्रन्थान्ताधिके च इति। तत्र ग्रन्थान्ताधिके इति सप्तमी विभक्तेः एकवचनं भवति, च इति अव्ययपदं भवति। एवं खलु। ग्रन्थस्य अन्तः ग्रन्थान्तः, तस्मिन् ग्रन्थान्ताधिके षष्ठी तत्पुरुषो भवति। एवं वा, अथवा ग्रन्थान्तश्च अधिकञ्च एवं विग्रहः कर्तव्यः। ग्रन्थान्तश्च अधिकञ्च ग्रन्थान्ताधिकं तस्मिन् ग्रन्थान्ताधिके एवं समाहारद्वन्द्वः कर्तव्यः। व्याख्याता किं कथयति? ग्रन्थान्तश्च अधिकश्चेति समाहारद्वन्द्वः। समीचीनम्। अतः अत्र समाहारद्वन्द्वः एव ग्राह्यः भवतु। अग्रे अनयोः अर्थयोरिति विद्यमानस्येति शेषः, अर्थात् सूत्रार्थः द्रष्टव्यः। किं कथयति? अनयोः अर्थयोः सहस्य स्यात् उत्तरपदे इति। अनयोः अर्थयोः नाम अनयोः नाम कयोः अर्थयोः? ग्रन्थान्तार्थे अधिकार्थे च गम्यमाने सः इत्यस्य स इति आदेशः स्यात् किल? ग्रन्थान्ते अपि च अधिकार्थे, ग्रन्थान्तार्थे अपि च अधिकार्थे विद्यमाने सति सः इत्यस्य स्थाने स इति आदेशो भवति इति तत्र सूत्रस्य अर्थः द्रष्टव्यः, सूत्रस्य अर्थः ज्ञातव्यः। समीचीनं। ग्रन्थान्त अधिक इत्यनयोः अर्थयोः विद्यमानः सः इति अर्थः ग्राह्यः। अतः एव उक्तं खलु अनयोः अर्थयोः सहस्य सः स्यात्, नाम अनयोः द्वयोः तत्र ग्रन्थान्तार्थे सः उपयुज्यते। पठितमेव अस्माभिः साग्निः इति, साग्नि इति उदाहरणम् अव्ययीभावसमासे पठितमासीत्, भवन्तः स्मरेयुः। अपि च अधिकार्थे अपि अस्य प्रयोगः भवति, तस्य उदाहरणं द्रक्ष्यामः। अतः अनयोः अर्थयोः विद्यमानः सः इति यदि क्वचित्, तर्हि तस्य स्थाने स इति आदेशः भवति कदा? उत्तरपदे परतः इति भवतु। उदाहरणं पश्यामः। समुहूर्तं ज्योतिषम् अधीते इति। समुहूर्तम् इति अर्थः कः पश्यन्तु। रूपं किं साधनीयं? समुहूर्तम् इति। अग्रे किं कथयति व्याख्याता? मुहूर्तविधिपरग्रन्थपर्यन्तं, नाम मुहूर्तविधिपरः यः ग्रन्थः वर्तते तं ग्रन्थपर्यन्तं ज्योतिश्शास्त्रम् अधीते इत्यर्थः। एवं किल इति अस्ति अत्र।
नाम अस्य अर्थः नाम नाम तद् यस्मिन् ज्योतिषग्रन्थे मुहूर्तज्ञानं वर्तते, तज्ज्योतिषग्रन्थपर्यन्तम् अध्ययनं करोति। यथा साग्नि इत्यत्र अस्माभिः पठितमासीत् खलु, अग्निग्रन्थपर्यन्तम् अधीते। एवमेव मुहूर्तविधिपरग्रन्थपर्यन्तं नाम मुहूर्तविधिपरः यः ग्रन्थः वर्तते, तं मुहूर्तविधिपरग्रन्थपर्यन्तं ज्योतिश्शास्त्रम् अधीते इति अर्थो भवति। एवं खलु। अग्रे कथयति अन्तवचने अव्ययीभावः अव्ययीभावे चाकाले इत्यत्र अस्तु अव्ययीभावे चाकाले इत्यतः अग्रिमः विषयः। भवन्तः अन्तवचने अव्ययीभावः इत्यस्मात् अनन्तरं पूर्णविरामं स्थापयितुं शक्नुवन्ति। अस्तु, इदानीं रूपसिद्धिं कुर्मः, ततः परम् अग्रिमां पङ्क्तिं स्पृशामः व्याख्यायाः। समुहूर्तम्, एवं खलु, समुहूर्तं ज्योतिषम् अधीते इत्येव विग्रहः तत्र, इति लौकिकविग्रहः तत्र। अपि च कीदृशः सः विग्रहः? अश्वपदविग्रहः इति। कुतः? तत्समासस्य नित्यत्वात्। तर्हि सः मुहूर्त अम् इति अलौकिकविग्रहः। अव्ययं विभक्तिसमीपसमृद्धिः इत्यनेन तदेव तत्र अन्तवचनार्थे साकल्यान्तवचनेषु इत्युक्तं खलु अन्ते। अन्तवचनार्थे तत्र अव्ययीभावसमासः भवति। अतः एव तत्र मुहूर्तपर्यन्तम् इति तत्र मुहूर्तपर्यन्तम् अधीते इति वयं विग्रहम् अपि कुर्मः। अतः तत्र अव्ययीभावसमासः प्रातिपदिकसंज्ञा सुबिलुकं किमायातं सः मुहूर्त इति लब्धं। सः मुहूर्त इत्यवस्थायां तत्र सः इत्यस्य स्थाने ग्रन्थान्ताधिके च इत्यनेन सूत्रेण स इति आदेशः। अतः स मुहूर्त इति तत्र आयाति। स मुहूर्त इत्यवस्थायां तत्र सुप्रत्ययः यः अस्ति तस्य नाव्ययीभावादतोऽन्तो पञ्चम्याः इत्यनेन अमादेशो भवति, लुक् च न भवति। अतः स मुहूर्तम् इति अव्ययीभावसमासस्थम् इदम् अव्ययं सम्पन्नं भवति। समीचीनम्। तर्हि तत्र साग्नि इत्यत्र सः स्थाने स इति आदेशः अनेन कुतः न कृतः इति जिज्ञासा जायते किल। तत्र भवन्तः यदि पश्यन्ति तर्हि अव्ययं विभक्ति इत्यत्र साग्नि इत्यत्र अस्माभिः अव्ययीभावे चाकाले इति सूत्रमारब्धं न वा? यद्यपि सा स्पष्टता इदानीं क्रियमाणा अस्ति, अग्रे करिष्यति, अग्रे वदिष्यति समाधानं कः व्याख्याता। परन्तु अव्ययीभावे चाकाले इति पश्यन्तु किं वदति। सहस्य सः स्यात् अव्ययीभावे न तु काले। कालस्य प्रतिषेधः तत्र उक्तः वर्तते। तत्र तदेव अन्ते इत्युक्त्वा अग्निग्रन्थपर्यन्तम् अधीते साग्नि इति उक्तं। समीचीनम्। अतः अव्ययीभावे चाकाले इत्यनेन साग्नि इत्यादिषु सः स्थाने स इति आदेशः विहितः। तद्वत् अव्ययीभावे चाकाले इत्यनेन प्रकृते अपि सः इत्यस्य स्थाने स इति आदेशः कुतो न विधीयते जिज्ञासा जायते खलु। तर्हि कथयति अग्रे किम्। अव्ययीभावे चाकाले, व्याख्यातारं पश्यन्तु। अव्ययीभावे चाकाले इत्यत्र कालपर्युदासात् अप्राप्ते सभावे ग्रन्थान्तग्रहणम् इति। तत्र कालवाचकस्य पर्युदासः उक्तः वर्तते। तत्र अग्निशब्दः ग्रन्थविशेषः, एवं खलु। तेन अग्निग्रन्थेन तत्र कालविशेषः न गम्यमानः भवति। कश्चन नाम तादृशः ग्रन्थः यत्र अग्नीनां विषये
यज्ञाग्नीनां विषये विवरणं वर्तते, तस्य ग्रन्थस्य अध्ययनपर्यन्तम् अधीते इति उच्यते। अत्र तु कालत्वं गम्यते इत्यर्थः। किं कालत्वं केन गम्यते चेत् मुहूर्तशब्दः यः अस्माभिः उपात्तः, मुहूर्तशब्दः कालवाचकः खलु, अतः कालवाचकत्वात् अव्ययीभावे च अकाले इत्युक्तं वा न वा? तर्हि तत्र अकाले इति प्रतिषेधः कश्चन उक्तः वर्तते। सः प्रतिषेधः कुतः उक्तः वर्तते? कालवाचकात् कालवाचके शब्दे सति तत्र सः इत्यस्य स्थाने स इति आदेशः न भवति। यथा सः पूर्वाह्णम् इति पठितमासीत् अस्माभिः अव्ययीभावे च काले, तत्र काले तु सः पूर्वाह्णं, तत्र पूर्वाह्ण इति शब्दः कालवाचकः आसीत्, अतः सः स्थाने स इति आदेशो न भवति। अत्र तु कालवाचकः मुहूर्तशब्दः श्रूयते समासे, अतः कालवाचके मुहूर्तशब्दे सत्यपि सः इत्यस्य स्थाने स इति आदेशो भवति। एतदर्थम् अत्र ग्रन्थान्तग्रहणं कृतं वर्तते। अतः एषा अत्र सूक्ष्मबुद्धिः कर्तव्या। अतः व्याख्यात्र अस्माकं कृते विषयः स्पष्टः कृतः एव। अव्ययीभावे च काले इत्यत्र कालपर्युदासात् अप्राप्ते, नाम मुहूर्त इति शब्दः कालवाचकः अस्ति, अतः तत्र तु पर्युदासः नाम निषेधः उक्तः वर्तते। नाम कालवाचके परतः सः इत्यस्य स इति न भवति इति, अव्ययीभावे च अकाले एवं रीत्या तत्र कश्चन प्रतिषेधः उक्तः वर्तते। अतः अप्राप्ते सभावे, नाम तेन अत्र सभावः न प्राप्तः वर्तते इति कृत्वा ग्रन्थान्तग्रहणम्, अतः अत्र ग्रन्थान्तग्रहणं कृतं वर्तते। विचिन्त्य सूत्रकारेण नाम प्रयोगं दृष्ट्वा तथा सूत्रकारेण तद्ग्रहणं कृतं वर्तते इत्यर्थः। समीचीनं। मूले इतोपि कश्चन विचारः उक्तः वा? एकम् उदाहरणमस्ति खलु इतोपि। एतावता तु अस्माभिः तत्र ग्रन्थान्तार्थे उदाहरणं दृष्टम्। इदानीम् अधिकार्थे अपि उदाहरणं द्रक्ष्यामः। अधिकार्थे उदाहरणमस्ति सद्रोणाखारी इति। सद्रोणाखारी इति तत्र प्रयोगस्तु साधनीयः वर्तते। सद्रोणा इति तत्र द्रोणेन सहिता इति विग्रहः क्रियते। सः द्रोण इति, सः द्रोणटा इति अलौकिकविग्रहः। तत्र व्याख्याता कथयति द्रोणपरिमाणात् अधिका इत्यर्थः। सद्रोण इत्यस्य नाम खारी अपि परिमाणार्थम् उपयुज्यमानं उपयुज्यमानः बृहत्पात्रविशेषः कश्चन पुरा। अतः सद्रोणाखारी कोऽर्थः कथयति व्याख्याता, द्रोणपरिमाणात् अधिका इत्यर्थः। नाम द्रोणस्य यावान् परिमाणः तत्परिमाणादधिकः परिमाणः अस्याः वर्तते, एवं खलु। तत्परिमाणात् अधिकं परिमाणम् अस्याः वर्तते, अतः एषा सद्रोणाखारी इत्युच्यते इति तु अर्थः उक्तः। तत्र कथयति तर्हि अस्माभिः तत्र द्रोणेन सह इत्यत्र समासार्थं किं कथयति व्याख्याता, मयूरव्यंसकादित्वात् सह शब्दस्य अधिकवाचिनः समासः सभावश्च इति। तत्र मयूरव्यंसकादिगणे तत्र अस्य शब्दस्य पाठं कृत्वा ततः अत्र समासः यः उक्तः वर्तते व्याख्यात्रा, तत्र स्वारस्यं किं स्यात्? किम् अत्र
तेन सहेति तुल्ययोगे इत्यनेन बहुव्रीहिः वक्तुं न शक्यते वा? द्रोणेन सह इति। तर्हि तत्र वस्तुतः द्रोणेन सह इति यदि कथयामः तर्हि अधिकार्थः गम्यते वा? सद्रोणा इति नाम नाम यः अर्थः अस्माभिः दृष्टः कः? नाम द्रोणः नाम द्रोणात् अधिका एषा खारी वर्तते, अर्थात् द्रोणपरिमाणात् अधिका एषा परिमाणवती खारी वर्तते इत्यर्थः यः दृष्टः सः अर्थः बहुव्रीहिः नाम तेन सहेति तुल्ययोगे इत्यनेन बहुव्रीहिः यदि स्वीक्रियेत तर्हि अर्थस्य तत्र पूर्तिः जायेत वा? नाम द्रोणपरिमाणादधिका भवति खारी इति यः अर्थः उक्तः तस्य अर्थस्य तत्र लाभः भवति वा, प्राप्तिः भवति वा इति चेत् तर्हि तु द्रोणस्यापि ग्रहणं स्यात्, अपि च खारी या वर्तते तस्याः अपि ग्रहणं स्यात्। यथा पुत्रेण सह आगतः पिता सपुत्रः इति उदाहृतं खलु। तर्हि तत्र सः नाम तत्र आगतौ तु द्वौ वर्तेते, अतः द्वयोः अपि बोधः तत्र जायते। एवमेव अत्र द्रोणेन सह खारी द्रोणेन सहिता इति यदि कथयामः तर्हि तत्र द्रोणस्यापि बोधः स्यात्, अपि च खार्याः अपि बोधः स्यात्। तत्र द्रोणपरिमाणात् अधिका एषा खारी इति अधिकार्थः तत्र गम्यते वा न वा इति तु चिन्तनीयम्। अतः एव एतादृश अर्थस्य अलाभादेव तत्र एषः व्याख्याता मयूरव्यंसकादित्वात् सहशब्दस्य अधिकवाचिनः समासः सभावश्च इति तत्र तस्मिन् गणे निवेश्य अत्र अधिकार्थे सति समासविधानम् अपेक्षितं समासविधानम् अन्यैः सूत्रैः च अप्राप्यमाणं समासविधानं कथयन् अस्ति व्याख्याता। अन्यथा तेन सहित तुल्ययोगे इत्यनेनैव कथयति स्म समासं, परन्तु तथा अत्र विग्रहस्य औचित्यं नाम तथा नाम किमित्युक्तं तेन सहेति तुल्ययोगे इत्यनेन तत्र औचित्यं न प्रतीयते अथवा एतेन न दृष्टं व्याख्यात्रा। अतः एव तत्र मयूरव्यंसकादिगणे तत्र अस्य शब्दस्य निवेशं कृत्वा सः तथा उक्तवान्। आम्, अत्र मयूरव्यंसकादिगणत्वात् नाम मयूरव्यंसकादयश्च इत्यनेन सूत्रेण समासः यः उक्तः सः व्याख्यातुः एव विचारः वा अथवा उद्ग्रन्थेषु अपि क्वचित् उक्तः इत्येतदर्थं तु काशिकाशेखरादयः ग्रन्थाः द्रष्टव्याः भवतु। सद्यः तु अस्माकं तु अत्र मुख्यः विषयः सः स्थाने स इति आदेशः, स तु आदेशः अस्माभिः ज्ञातः एव। अपि च मयूरव्यंसकादित्वाद् वा भवतु समासः अपि कृतः। सद्रोण इत्यस्मात् शब्दात् सुप्रत्यये सति सद्रोणा इत्यस्मात् तत्र टापि सति सुप्रत्ययः आयाति। हल्ङ्यादिना सोर्लोपे सति स्वद्रोणा इति रूपं सिद्धं भवति। खारी इत्यस्य विशेषणं भवति, अतः सद्रोणा इति स्त्रीलिङ्गे व्यवह्रियते इति भवतु इति एतावान् विशेषः एतत् सूत्रगतः वर्तते ग्रन्थान्ताधिके च इति भवतु। ततः अग्रिमं सूत्रम् इदानीं वयं प्रविशामः। अग्रिमं सूत्रं भवति एवं द्वितीये चानुपाख्ये इति। अष्टाध्याय्याम् अपि साक्षात् अग्रिममेव सूत्रं भवति। तत्र द्वितीये इति सप्तम्यन्तं पदं भवति, च इति अव्ययपदं भवति, अनुपाख्ये इति सप्तमी विभक्तेः एकवचनं भवति। तत्र
न उपाख्यम अनुपाख्यम तस्मिन् अनुपाख्ये। एवं किल। विशिष्टा तो व्युत्पत्तिः अस्य वक्ष्यते, व्याख्यात्रा एव वक्ष्यते। अत्र सहस्य ससंज्ञायाम् इत्यस्मात् सूत्रात् सहस्य सः इति अनुवर्तते, इति पदद्वयम् अनुवर्तते। उत्तरपदे इत्यस्य अधिकारस्तु वर्तते एव। तर्हि प्रविशामः व्याख्यानं। किं कथयति? द्वितीये चानुपाख्ये कथयति अप्रधाने असहाये द्वितीयशब्दः लाक्षणिकः इति। द्वितीय यः शब्दः वर्तते सः शब्दः अप्रधानार्थे अथवा असहायार्थे तत्र लक्षणया तस्य तादृशः अर्थः स्वीक्रियते। द्वितीयः नाम अप्रधानः अथवा असहायः इति लाक्षणिकः तस्य अर्थः स्वीक्रियते। शक्त्यर्थः न, लाक्षणिकः अर्थः स्वीक्रियते। समीचीनं। कथयति उपाख्यायते प्रतीयते, उपलभ्यते। उपाख्यायते अर्थात् प्रतीयते अथवा उपलभ्यते इति उपाख्यम् इति उपाख्यं भवति। कथयति तद् अन्यत् अनुपाख्यं। तस्मात् अन्यद् यद् वर्तते तद् अनुपाख्यं भवति। आहत्य अर्थं कथयति अनुमेयम् इति यावत्। अनुपाख्यं नाम अनुमेयम् इति। यस्य अनुमानं क्रियते तत् अनुमेयं भवति वा न वा? अनुमानविषये च भवतां सामान्येन परिचयः स्यात्। यथा पर्वते वह्निः अथवा पर्वतो वह्निमान् धूमात्, धूमं दृष्ट्वा तत्र वह्नेः अनुमानं क्रियते। एवं किल। नाम धूमः दृश्यते अतः आं निश्चयेन तत्र वह्निः अस्ति इति। अतः किं कथयति किमुक्तम् अनुपाख्यं नाम प्रतीयते उपलभ्यते इति उपाख्यं। तद् अन्यत् नाम तस्मात् भिन्नं यद् भवति तद् अनुपाख्यं भवति। सूत्रे अनुपाख्ये इति आगतं खलु, तस्य अर्थं बोधयन् अस्ति। द्वितीयशब्दस्य तु अर्थः उक्तः एव। अनुपाख्यं नाम अनुमेयम् इति। नाम यस्य अनुमानं क्रियते तद् अनुमेयम् इति यावत् इति अर्थः लभ्यते। कस्मात्? अनुपाख्ये इति शब्दात् इति अर्थः। तदाह अतः सूत्रार्थम् एवं कथयति। किं कथयति? अनुमेये द्वितीये सहस्य सः स्यात् इति। एवं खलु। अग्रे कथयति सहायवाचिन्युत्तरपदे परतः इत्यर्थः। सहायवाचिनि उत्तरपदं यदा परतः भवति तदा सः इत्यस्य स्थाने स इति आदेशो भवति इत्यर्थः खलु। नाम अप्रधानः द्वितीयशब्दस्य कः अर्थः? अप्रधानाः इत्यर्थः खलु दृष्टः। अप्रधानः अनुमेयश्च यः वर्तते अथवा अप्रधानवाचकम् अथवा अनुमेयवाचकं तत्र यद् उत्तरपदं वर्तते तादृश उत्तरपदे परतः सः इत्यस्य स्थाने स इति आदेशो भवति इत्यर्थः। परन्तु अत्र व्याख्याता कथयति खलु सहायवाचिनि उत्तरपदे इति कथयति खलु। उपरि तु उपाख्यायते प्रतीयते उपलभ्यते इति उपाख्यम् इति उक्तवान्। तद् अन्यत् अनुपाख्यम् इति उक्तं खलु। तस्मात् भिन्नम् अनुपाख्यम् इति कथयति खलु इति। अपि च ततः अपि पूर्वं किम् उक्तवान्? अप्रधाने असहाये द्वितीयशब्दः लाक्षणिकः। द्वितीयशब्दः असहाये असहायार्थे लाक्षणिकः इत्युच्यते। तर्हि असहायः यदि तर्हि सहायवाचिने उत्तरपदे इति कथं कथयति? असहायवाचिने उत्तरपदे इति कथनीयं खलु इति मम भाति। सहायवाचिने उत्तरपदे इति यदुक्तं तत्र सङ्गतिः कथमिति भवन्तः श्रोतारः अपि चिन्तयन्ति।
मया एव यदि सम्यक् अत्र न शङ्कितं तर्हि ममपि परिष्कारं कुर्वन्ति इति मम भाति। यतः अप्रधाने इति उक्तं खलु उपरि अप्रधाने नाम असहाये, तर्हि सहायवाचिनि उत्तरपदे परतः इति कथमुच्यते? असहायवाचिनि उत्तरपदे परतः इति वक्तव्यम्। अथवा अप्रधाने अनुमेये, तत्र द्वितीये च अनुपाख्ये इत्यत्र द्वितीये अनुपाख्ये इत्यनयोः विशेषविशेषणभावः अवगन्तुं शक्यः। नाम कीदृशे द्वितीये परतः यद् अनुपाख्यं वर्तते तादृशे द्वितीये परतः इत्यर्थः, वा न वा? परन्तु व्याख्याता तत्र सूत्रस्य सरलीकरणं कुर्वन् यदा कथयन्नस्ति व्याख्यायां, किं नाम सहायवाचिनि उत्तरपदे परतः, सहाय द्वितीय इत्यस्य शब्दस्य असहायार्थः उपरि उक्तः एव खलु भवता। अतः सहायवाचिनि इति कथमुच्यते? असहायवाचिनि इति खलु वक्तव्यम् इति मम मनसि शङ्का जायमाना अस्ति। कदाचित् सहायवाचिनि इत्यत्र प्रकारान्तरेण समन्वयनं स्यात्, परन्तु तत् समन्वयनं सद्यः मम तु न स्फुरति। भवतु, परन्तु भवन्तः सद्यः सूत्रार्थः यः वर्तते तत्र बुद्धिं कुर्वन्तु। अनुमेये द्वितीये सहस्य सह स्यात्। कः अर्थः वस्तुतः? अनुमेयः अनुमेयम् इति अर्थः कुतः लब्धः इति अस्माभिः दृष्टमेव। अनुपाख्ये इत्यस्मात् अनुमेये इति अर्थः लब्धः। द्वितीये नाम अप्रधाने इत्यर्थः तत्र अवगन्तव्यः। तर्हि अनुमेये अप्रधाने सहस्य सह स्यात्, नाम सः इत्यस्य स्थाने स इति आदेशो भवति इत्यर्थः। समीचीनम्। उदाहरणे प्रविशामः। उदाहरणं वर्तते सराक्षसीका निशा। उदाहरणं साधनीयं वर्तते अस्माभिः। सराक्षसीका इति नाम निशा या वर्तते एषा निशा सराक्षसीका वर्तते इति। तर्हि कथं तत्र विग्रहः कर्तव्यः? राक्षसीभिः सह, एवं खलु? राक्षसीभिः सह, एवं किल? कथयति व्याख्याता तेन सहेति तुल्ययोगे इति बहुव्रीहिः। अनेन बहुव्रीहिः समासो भवति। तर्हि सः राक्षसीभिस् इति आसीत् खलु समासे। प्रातिपदिकसंज्ञायां सुब्लुकि च किं लभ्यते? सः राक्षसी इति लभ्यते। एवं खलु? तेन सहेति तुल्ययोगे इत्यनेन समासः कृतः खलु। अतः सः राक्षसी इति लभ्यते। सः राक्षसी इत्यवस्थायां द्वितीये चानुपाख्ये इत्यनेन सूत्रेण सः स्थाने स इति आदेशः। एवं खलु? स राक्षसी। अपि च अत्र नज्जिरुतश्च इत्यनेन कप् प्रत्ययः अस्माभिः पठितः पूर्वं। समासान्तः बहुव्रीहिः समासान्तः कप् इति प्रत्ययः, तस्य क इति अवशिष्यते, पकारस्य इति संज्ञा भवति। अतः किमायातं? स राक्षसी क। तत्र स राक्षसीक इत्यस्मात् स्त्रीत्वविवक्षायां टाप् प्रत्ययः स राक्षसीका, सुप्रत्ययः हल्ङ्यादिर्नाथोर्लोपे सति स राक्षसीका इति प्रयोगः भवति सिद्धः। किं कथयति अग्रे? अनुमेय राक्षसी सहिता निशा इत्यर्थः इति। नाम काचिद् राक्षसी या वर्तते सा राक्षसी तत्र अनुमेया वर्तते। सा राक्षसी तत्र नास्ति, तस्याः तत्र नाम अविद्यमानता वर्तते। तत्र सा न पुरतः न वर्तते। एवं खलु? परन्तु अनुमेया सा वर्तते। रात्रिं दृष्ट्वा, यथा धूमं दृष्ट्वा ओह अत्र वह्निः, अरे रात्रिः, तथा रात्रिः, कृष्णा रात्रिः एषा वर्तते, अवश्यम् अस्यां अथवा तथा भीतिदायिनी एषा रात्रिः वर्तते, अवश्यम् अस्यां रात्रौ तत्र राक्षस्याः वासः अथवा राक्षस्याः तत्र विद्यमानता वर्तते। यद्यपि राक्षसी पुरतः नास्ति,
सा तु अनुमेया वर्तते इति विशेषः अस्ति अस्मिन् उदाहरणे। तदेव कथयति अनुमेयराक्षसी सहिता निशा इति। तदाह किमाह मूले पश्यन्तु राक्षसी साक्षादिति। नाम उदाहरणस्य तत्र इतोपि अर्थस्पष्टं कुर्वन् अग्रे ग्रन्थे मूले एव कथयति। किं कथयति? राक्षसी साक्षात् अनुपलभ्यमाना। नाम राक्षसी साक्षात् तत्र नोपलभ्यमाना वर्तते, एवं किल? निशया अनुमीयते, नाम निशया राक्षसी अनुमीयते इत्यर्थः। अतः अनुमेयरूपा राक्षसी वर्तते, एवं खलु? अपि च सा अनुमीयते, नाम तत्र सा नास्ति एव, अतः अप्रधाना अपि अस्ति। अतः द्वितीयचानुपाख्ये इति उक्तं। नाम अनुमेये द्वितीये नाम अप्रधाने इत्युक्तमेव। सहस्य स इति स्यात् आदेशः। अतः राक्षसीका स राक्षसीका निशा इति अस्माभिः प्रयोगः तत्र क्रियते। अर्थः तु कः? अनुमेयराक्षसी सहिता निशा एषा इत्यर्थः। निशा सामान्येन निशा तु निशा एव, नाम रात्रिस्तु सा रात्रिरेव, परन्तु तां रात्रिं दृष्ट्वा तत्र कस्याश्चित् काचित् राक्षसी अस्यां निशायां भवति वा इति, तथा भयावहा एषा निशा वर्तते इति। अतः तादृशे अनुमेये द्वितीये राक्षसी इति शब्दे परतः सः इत्यस्य स्थाने स इति आदेशः भवति। अतः स राक्षसीका निशा इति उदाहरणं तत्र सिद्धं भवति इत्यर्थः। वा न वा? अत्र राक्षसी इत्येव शब्दः स्वीकर्तव्यः इति नास्ति। भवन्तः यत्र अनुमेये द्वितीये अनुमेयत्वं द्वितीयत्वं च कस्यचित् शब्दस्य परतः विद्यमानस्य गम्यमानं वर्तते, तत्र भवन्तः तत्स्थले भवन्तः अन्यदपि उदाहरणं स्वीकर्तुं शक्नुवन्ति। वृत्तिकारेण काशिकाकारेण तत्र एवम् उदाहरणानि स्वीकृतानि, इदमपि स्वीकृतं, परन्तु अन्यानि अपि स्वीकृतानि। साग्निः कपोतः, सपिशाचा वात्या इति, सराक्षसी शाला, सराक्षसीका शाला इत्यपि निशा एव स्वीकृता इति नास्ति। शाला, तेन शाला इति स्वीकृतं। शालायां प्रविशामः, तत्र यद्यपि अस्माकं भ्रमः एव भवति, शाला वर्षेभ्यः न उद्घाटिता सा, तत्र अन्तः गत्वा तथा एकान्तं वर्तते, भीतिरेव जायते। अतः तत्र कश्चन शब्दः यदि एवं स्वाभाव्येनापि जातः यदि, तदा वयं चिन्तयामः, अरे अत्र तु किमपि अस्ति, ओहो अत्र तु किमपि काचित् पिशाचिनी अस्ति, राक्षसी अस्ति। अतः वयं शालामेव कथयामः, अरे तत्र न गन्तव्यं, सा तु शाला सराक्षसीका शाला वर्तते इति। अतः एतादृशप्रसङ्गे तत्र सः इत्यस्य स्थाने स इति आदेशो भवति इत्यर्थः। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते, द्वितीये चानुपाख्ये इति। इदानीम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं तावत् पुनः कानिचन सूत्राणि विहाय अग्रे पठितं। किम् अस्ति सूत्रं? समानस्य छन्दस्य मूर्धप्रभृत्युदर्केषु इति। चतुरशीतितमं सूत्रं। तर्हि द्वितीयचानुपाख्ये तदनन्तरम् अष्टाध्याय्यां दृष्टिं कुर्मः। अव्ययीभावे चाकाले पठितं सूत्रं। क्व? अव्ययीभावप्रकरणे। वोपसर्जनस्य पठितं सूत्रं। क्व? प्रायः तत्पुरुषप्रकरणे। अग्रे प्रकृत्या शिशी इत्यपि सूत्रं पठितं। ततः अग्रे समानस्य छन्दस्य मूर्धप्रवृत्त्यदुर्केषु। ततः अग्रे इदं सूत्रं वर्तते, यच्च अस्माभिः अधुना अस्ति पठ्यमानम्। अस्तु,
अष्टाध्याय्यां निश्चयेन तत्र सूत्रक्रमः सूत्रपरिचयः च भवतु इति मया वारं वारम् उच्यते। अतः एव भवन्तः अपि अष्टाध्यायीं पुरतः संस्थाप्य अध्ययनं कुर्वन्तः भवन्ति इति अहं विश्वसिमि। अस्तु, तत्र पदच्छेदः पदपरिचयः समानस्य इति प्रथमं पदं, तत्र षष्ठ्यन्तं पदं, तत्र समानशब्दः मूलशब्दः भवति, तस्य षष्ठीविभक्तेः एकवचनम्। अग्रे किं छन्दसि, छन्दसि इति सप्तमीविभक्तेः एकवचनं भवति। छन्दो नाम वेदः इति वयं जानीमः, यद्यपि अन्येपि बहवः अर्थाः तस्य भवन्ति। वृत्तविशेषः अपि छन्दः भवति, परन्तु अत्र वेदः इत्यर्थः व्याख्यानात्। ततः अग्रिमं पदं तृतीयं पदं छन्दसि इति सप्तमीविभक्तेः एकवचनं खलु, नपुंसकलिङ्गे भवति छन्दस् इति शब्दः। ततः अग्रे मूर्धप्रभृत्युदर्केषु इति सप्तमीविभक्तेः बहुवचनं भवति। तत्र कथं विग्रहः, मूर्धा च प्रभृतिश्च उदर्कश्च, एवं विग्रहः क्रियते। मूर्धप्रभृत्युदर्काः इतरेतरयोगद्वन्द्वः भवति, तेषु मूर्ध नैव ततः अपि पूर्वं मूर्ध नैव, तृतीयं पदं किम् अस्ति, मया किमुक्तं, मूर्धप्रभृत्युदर्केषु इत्युक्तं वा, नैव तत्र यण् अस्ति खलु, छन्दसि अमूर्धप्रभृत्युदर्केषु, तृतीयं पदं किम् अस्ति, अमूर्धप्रभृत्युदर्केषु, अकारोपि अस्ति तत्र, नाम निषेधः अस्ति तत्र। अस्तु, तर्हि मूर्धा च प्रभृतिश्च उदर्कश्च मूर्धप्रभृत्युदर्काः इतरेतरयोगद्वन्द्वः किल, न मूर्धप्रभृत्युदर्काः अमूर्धप्रभृत्युदर्काः तेषु, तेषु केषु, अमूर्धप्रभृत्युदर्केषु इति प्रतिषेधः अस्ति अत्र। नै तत्पुरुषसमासः अत्र भवति। तत्रापि इतरेतरयोगद्वन्द्वगर्भनय तत्पुरुषसमासो भवति। समीचीनं। तत्र सप्तमीश्रवणेन तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा उपतिष्ठते, निमित्तसप्तमी एषा। परन्तु निषेधः कृतः अस्ति, नाम एतेषु परेषु न, नाम एते शब्दाः यदा परतः भवन्ति, मूर्धन् इति अथवा प्रभृति इति शब्दः अथवा उदर्क इति शब्दः, एते शब्दाः यदा परतः भवन्ति तदा न भवति, सः इत्यस्य स्थाने स इति न भवति इति सूत्रार्थं वयं विस्तरेण द्रक्ष्यामः। तत्र नैव, सः इत्यस्य तु निवृत्तिः जाता, सः इति नानुवर्तते। कुतः, यतः समानस्य इति आरब्धं वर्तते। इदानीं वयम् एतावत्पर्यन्तम्, इतः पूर्वं सः शब्दस्य स्थाने स इति आदेशविधायकानि सूत्राणि सहस्य सत्संज्ञायाम् इत्यतः आरभ्य अष्टाध्याय्यां प्रकृत्या शिशि एतावत्पर्यन्तं पठितानि। इतः परं समान इति शब्दस्य स्थाने स इत्येतस्य आदेशस्य विधानम् अस्माभिः अग्रे पठिष्यते। अतः सः इति तु निवृत्तम्, अतः किम् अनुवर्तते, केवलः सः इति अनुवर्तते। कुतः अनुवर्तते, सहस्य सत्संज्ञायाम् इत्यस्मात् सूत्रात् अनुवर्तते इत्यर्थः। समीचीनम् इति पदच्छेदः। सूत्रार्थः द्रष्टव्यः अधुना। व्याख्याता किमपि कथयति वा? समानः प्रभृतिः आद्यवयवः येषाम् इति विग्रहः। समानप्रभृतिः नैव पूर्वं कुत्र व्याख्या त्यक्ता आसीत्, राक्षसी साक्षादिति। अस्तु, तदनन्तरं समानस्य न तु मूर्धादिष्विति। अस्तु, इत्यतः आरभ्य, नाम सूत्रार्थचिन्तनादारभ्य वयं श्वः पठिष्यामः। अद्यतनपाठः एतावानेव। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। समीचीनम्। एवञ्च अत्र अस्माभिः अद्य तदेव रात्रेः कृतिविभाषा सहस्य संज्ञायां ग्रन्थान्ताधिके च इति विषयः पठितः। द्वितीयचानुपाख्ये इत्यपि पठितः। समानस्य छन्दस्य इत्यादि पठ्यमानं वर्तते। एवञ्च क्षन्तव्यः समासाश्रयविधिप्रकरणस्य 14 पाठः अपि समाप्तिं गतः। अग्रिमे पाठे समानस्य छन्दस्य मूर्ध इति सूत्रस्य विचारमादाय उपस्थिताः भवामः। अत्र तावता सर्वेभ्यः श्रोतृभ्यः नमस्कारः।